भगवते वासुदेवाय। शौनक उवाच महीं प्रतिष्ठामध्यस्य सौते स्वायम्भुवो मनुः कान्यन्वतिष्ठद्वाराणि मार्गायावरजन्मना क्षत्ता महाभागवतः कृष्णस्यैकान्तिकः सुहृत् यस्तत्याजाग्रजं कृष्णे सापत्यमघवानिति द्वैपायनादनवरो महित्वे तस्य देहजः सर्वात्मनाश्रितः कृष्णं तत्परांश्चाप्यनुव्रतः किमन्वपृच्छन्मैत्रेयं विरजास्तीर्थसेवया उपगम्य कुशावर्त आसीनं तत्त्ववित्तमम् तयोः संवदतोः सूतप्रवृत्ताः ह्यमलाः कथाः आपो गाङ्गा इवाघग्नेर्हरेः पादाम्बुजाश्रयाः तानः कीर्तय भद्रन्ते कीर्तन्योदारकर्मणः रसज्ञः को नु तृप्येत हरिलीलामृतं पिबन् एवमुग्रश्रवाः पृष्टऋषिभिर्नैमिषायनैः भगवत्यर्पिताध्यात्मस्थानाः श्रूयतामिति। सूत उवाच हरेर्धृतक्रोडतनोः स्वमायया निशम्य गोरुद्धरणं रसातलात् लीलां हिरण्याक्षमवज्ञया हतं सञ्जातहर्षो मुनिमाह भारतः। विदुर उवाच प्रजापतिपतिः सृष्ट्वा प्रजासर्गे प्रजापतीन् किमारभत मे ब्रह्मन् प्रब्रोह्यव्यक्तमार्गवित् ये मरीच्यादयो विप्रायस्तु स्वायम्भुवो मनुः ते वै ब्रह्मण आदेशात् कथमेतदभावयन् सद्वितीयाः किमसृजन् स्वतन्त्रा उत कर्मसु आहोस्वित्संहताः सर्व इदं स्म समकल्पयन्। मैत्रेय उवाच दैवेन दुर्वितर्केण परेणानिमिषेण च जातक्षोभाद्भगवतो महानासीद्गुणत्रयात् रजः प्रधानान्महतस्त्रिलिङ्गो दैवचोदितात् जातः ससर्जभूतादिर्वियदादीनि पञ्चशः तानि चैकैकशस्रष्टुमसमर्थानि भौतिकम् संहत्य दैवयोगेन हैममण्डमवासृजन् शोषयिष्टाब्धिसलिले आण्डकोशो निरात्मकः साग्रं वै वर्षसाहस्रमन्ववात्सीत्तमीश्वरः तस्य नाभेरभूत्पद्मं सहस्रार्कोरुदीधिति सर्वजीवनिकायौको यत्र स्वयमभूत् स्वराट् सोऽनुविष्टो भगवता यस्येते सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वया सदर्जच्छायया विद्यां पञ्चपर्वाणमग्रतः तामिस्रमन्धतामिस्रन्तमो मोहो महातमः विससर्जात्मनः कायन्नाभिनन्दं स्तमोमयम् जगृहुर्यक्षरक्षांसि रात्रिं क्षुत्रिट्समुद्भवाम् शुत्रुभ्यामुपसृष्टास्ते तञ्जग्धुमभिदुद्रुवुः मा रक्षतैनं जक्षध्वमित्यूचुः क्षुत्रिडर्दिताः देवस्तानाः संविघ्नो मामाञ्जक्षत रक्षत अहो मे यक्षरक्षांसि प्रजायूयं बभूविधा देवताः प्रभयाया दीव्यन् प्रमुखतो सृजत् ते अहार्षुर्देवजन्तो विसृष्टान्तां प्रभामहः देवो देवाञ्जघनतः सृजति स्मातिलोलुपान् त एनं लोलुपतया मैथुनायाभिपेदिरे ततो हसंस भगवानसुरैर्निरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीतः परापतत् स उपव्रज्य वरदं प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानामनुरूपात्मदर्शनं पाहि मां परमात्मंस्ते प्रेषणेनासृजं प्रजाः ता इमायभितुं पापा उपाक्रामन्ति मां प्रभो त्वमेकः किल लोकानां क्लिष्टानां क्लेशनाशनः
त्वमेकः क्लेशदस्तेषामनासन्नपदान्तव सोऽवधार्यास्य कार्पण्यं विविक्ताध्यात्मदर्शनः विमुञ्चात्मदनं घोरामित्युक्तो विमुमोचः ताङ्क्वणच्चरणां भोजां मदविह्वललोचनां काञ्चीकलापविलसद्दुकूलच्छन्नरोधसम् अन्योन्यश्लेषयोत्तुङ्गनिरन्तरपयोधरां सुनासां सुद्विजां स्निग्धहासलीलावलोकनाम् गूहन्तीं व्रीडयात्मानं नीलालकवरोधिनीम् उपलभ्यासुराधर्म सर्वे सम्मुमुहुः स्त्रियम् अहो रूपमहो धैर्यमहो अस्यानवं वयः मध्ये कामयमानानामकामेव विसर्पति वितर्कयन्तो बहुधा सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विश्रम्भात् पर्यपृच्छन् कुमेधसः कासि कस्यासि रम्भोरुको वार्थस्तेऽत्र भामिनि रूपद्रविणपण्येन दुर्भगान्नो विबाधसे या वा काचित्त्वमबले दिष्ट्या सन्दर्शनं तव उत्सुनोषीक्षमाणानां कन्दुकक्रीडया मनः नैकत्र ते जयति शालिनि पादपद्मं घन्त्यामुहुः करतलेन पतत्पतङ्गम् मध्यं विषीदति बृहत्स्तनभारभीतं शान्तेव दृष्टिरमलासु शिखासमूहः इति सायन्तनीं सन्ध्यामसुराः प्रमदायतीं प्रलोभयन्तीं जगृहुर्मत्वा मूढधियस्त्रियम् प्रहस्य भावगम्भीरं जिघ्रन्त्यात्मानमात्मना कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसाङ्गणान् विससर्ज तनुन्तां वै ज्योत्स्नां कान्तिमतीं प्रियां त एव चाददुः प्रीत्या विश्वावसुपुरोगमाः सृष्ट्वा भूतपिशाचांश्च भगवानात्मतन्द्रिणा दिग्वाससो मुक्तकेशान् वीक्ष्य चामीलजदृशौ जगृहुस्तद्विसृष्टान्तान् जृम्भणाख्यान् तनुं प्रभोः निद्रामिन्द्रियविक्लेदो यया भूतेषु दृश्यते येनोच्छिष्टान् धर्षयन्ति तमुन्मादं प्रचक्षते ऊर्जस्वन्तं मन्यमान आत्मानं भगवानजः साध्यान् गणान् पितृगणान् परोक्षेणासृजत्प्रभुः त आत्मसर्गन्तं काजं पितरः प्रतिपेदिरे साध्येभ्यश्च पितृभ्यश्च कवयो यद्वितन्वते सिद्धान् विद्याधरांश्चैव तिरोधानेन सोऽसृजत् तेभ्यो ददात्तमात्मानमन्तर्धानाख्यमद्भुतम् स किन्नरान् किंपुरुषान् प्रत्यात्म्येनासृजत्प्रभुः मानयन्नात्मनात्मानमात्माभासं विलोकयन् ते तु तज्जगृहोरोपं त्यक्तं यत्परमेष्ठिना मिथुनीभूय गायन्तस्तमेवोषसि कर्मभिः देहेन वै भोगवता शयानो बहुचिन्तया सर्गेऽनुपचिते क्रोधादुत्ससर्जः तद्वपुः ये हीयन्तामुतः केशा अहयस्तेऽङ्गजज्ञिरे सर्पाः प्रसर्पतः क्रूरा नागा भोगोरुकन्धराः स आत्मानं मन्यमानः कृतकृत्यमिवात्मभूः तदा मनोन् ससर्जान्ते मनसा लोकभावनान् तेभ्यः सोऽत्यसृजत् स्वीयं पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टाः प्रशंसुः प्रजापतिम् अहो एतज्जगत्स्रष्टः सुकृतं वदते कृतं प्रतिष्ठिता क्रिया यस्मिन् साकमन्नमदामहे तपसा विद्यया युक्तो योगेन सुसमाधिना ऋषिर्हृषीकेशः ससर्जाभिमताः प्रजाः तेभ्यश्चैकैकशः स्वस्य देहस्यांशमदादजः यत्तत्समाधियोगर्धितपो विद्याविरक्तिमत्
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 20ोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।